असुरौ चोग्रौ प्रसुप्तां च जनार्दनं तुष्टावयोगनिद्रां त्वाम् एकाग्रहृदयस्थिता विभोजनार्थाय हरे हरिं प्रकृदालयां विश्वेश्वरीं जगद्धात्रीं श्रीसंहारकारिणे निद्रां भगवतीं विष्णो अतुलां तेजसा प्रभो ब्रह्मोवाच त्वं स्वाहा त्वं सदा त्वं हि वषट्कारसुरात्मिकां सुदात्मक्षरे नित्ये सुधामात्रान्विकस्थिताम् अर्धमात्रां स्थिता नित्यां ज्ञानोच्चाये विशेषतां त्वमेव सन्ध्या सावित्रे त्वं देवी जननी परा त्वयैतध्यायते विश्वं त्वयैतद्विज्यते जगत् त्वयैतत्पाल्यते देवी त्वं मन्स्यन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च बालने तदा संहृते रूपान्ते जगतो अस्य जगन्मये महाविद्या महामाया महामेधा महास्मृति महामोहा च भवति महादेवी महासुरे प्रकृतिस्त्वं हि सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रि मोहरात्रिश्च दारुणा त्वं श्रीसमीश्वरी त्वं हि त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तदा तुष्टे त्वं शान्तिर्शान्तिरेव च यज्ञिनी शूलिनी घोरा यतिनी चक्रिणी तथा शङ्खिनी चापिनी बाणा भूषुण्डे परिधायुधा सौम्यधरा शेषा सौम्यभ्यस्तुतिय सुन्दरे परापराणं परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिदा वस्तु सदसद्भागिराज्ञे तस्य सर्वस्य या शक्ति स्वात्माङ्गीं स्तूयसे तदा यया त्वया जगत्सृष्टा जगत्पादात्यो जगत् सोऽनिद्रावशं नीता अस्त्वां क्रोधुमिहेश्वरा शरीरग्रहणम् अहमीशानमेव च कालिदासे यतोतस्त्वां आस्तोतुं शक्तिमान् भवेत् सा त्वमेतं प्रभावे मोहयेतौ दुराधर्षौ असुरौ मधुवैढवौ प्रबोधं च जगत्स्वामी नीयतामच्युतो लघो बोधश्च क्रियतामस्य बन्धुभेदौ महासुरौ ऋषिरुवाचाम् एवं स्तुता तथा देवी तामसी तत्र वेदसां विष्णो प्रबोधनार्थाय निहन्तुं मधुवैढवौ नेत्रस्यानासिका बाहु हृदयेभ्यस्तधोरसा निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मना उदस्थौ च जगन्नाथ तया मुक्तो धनाधना एकाकर्णरेही शयनात्